ହ୍ୟାଲୋ ହାଏ ନମସ୍କାର ସାଙ୍ଗମାନେ। ଆଜି ଚାଲନ୍ତୁ ଦେଖିବା ସାରଙ୍ଗଗଡ଼ ଶିବ ମନ୍ଦିର, ଭାରି ପ୍ରତ୍ୟକ୍ଷ ମନ୍ଦିର। ଏ ଦେଖନ୍ତୁ, ମୋ ପୁଅ ଆଉ ମୋ ଭାଣିଜୀ ଭାରି ଖୁସି, କାହିଁକି ନା ସେମାନେ ମନ୍ଦିର ଯାଇଛନ୍ତି। ଏବେ ନନା ଆସିଲାଣି, ପୂଜା ଆରମ୍ଭ କରିବେ। ଚାଲନ୍ତୁ ସେମାନଙ୍କର ମନ୍ତ୍ର ଶୁଣିବା। ମନ୍ତ୍ର ନା ଭାରି ଶାନ୍ତି ଲାଗେ ମନକୁ। रत्नाकल्पितवन्दं परमोहरं देवं स्वादिष्टवन्दं निखिलवैभवं पञ्चवक्रं त्रिनेत्रं नमः शिवाय जले सुदवाय महापार्थं सप्तमं देवदेवसमेतं तथासमं नवमं स्वर्णानं दशमं पार्वतीप्रियं एकादशं द्वादशं शिवमुच्यते। ॐ नमः शिवाय। ॐ सत्यदासमन्त्रस्यः वरऋषिः अनुष्टुभ छन्दः वाद्यो देवता मम लिङ्गार्चने युगवनं शिवाय। ॐ सत्यामि सददाताय नमः, वामदेवाय नमः, ज्येष्ठाय नमः, श्रेष्ठाय नमः, कालाय नमः, रुद्राय नमः। ॐ कलविकरणाय नमः, ॐ बलविकरणाय नमः, ॐ बलबलाय नमः, ॐ सर्वभूतदमनाय नमः, ॐ मनमनाय नमः, ॐ आगुरुवे नमः, सागुरुवे नमः, गुरुगुरुतरभ्यं सर्वपापभ्य। ॐ नमः शिवाय। सकण्ठं सुरेशं विश्वाधारं स्फटिकसदृशं शुभ्रवर्णं सुभागं गौरीकान्तं दिदयनयनं जोगिविधानगम्यं वन्दे शम्भुभवभयहरं सर्वलोकैकनाथं। ॐ नमः शिवाय। जले सुदेवाय महादेवा शम्भु रत्नं कल्पितमासनं हिमजले स्नानं दिव्याम्बरं नानारत्नविभूषितं रूपमता मोदगीतचन्दनं जाति चम्पकवेलपत्ररचितं पुष्पं तं धूपं तथा दीपं देवजन दीपसुपते हृत्कल्पितं गृहं तं नमः शिवाय। जले सुदेवाय महादेवा शम्भु सुवर्णे नवरत्नखण्डखण्डिते पात्रे घृतं पायसं भक्षु पञ्चविधपयदधियुक्तं ब्रह्मफलं पानकं शाकानां तुलसीकरं कर्पूरखण्डजुलं ताम्बूलमनसमयविरचितं भक्त्या नमः शिवाय। ॐ तत्सर्ववर्धन उर्वारुणवनभ्यं त्रिनेत्राचारुभासिनि सर्वलक्षण सम्पन्नं मध्यन्तशेखरं शत्रुभोजं सङ्कटकरधरभासुरिप्रेमिते त्रिशूलनिरीक्षणं महिषं शिववाहिनी मुक्तकमलशतकण्ठा मुनिर्विस्तुति पाठकै श्रीदेवी गणेशस्था कुमारी वितसरितं सर्वकामप्रदा दुर्गां वरदं भक्तवत्सलं देवी सर्वभूतेषु मातृरूपेण संस्थिता। नमस्ते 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 नमो नमः।